ब्रह्मरूपोऽसि ज्योतिषां प्रभरव्ययः भोदीपदेव रूपस्त्वं कर्मसाक्ष्ये हि अविघ्नकृते यावत् कर्म समाप्ति स्यात् तावत् त्वं सृष्टिरो भवः अनि प्रार्थिस्तु सर्वमङ्गलां तयो संस्मरणात् पुंसां सर्वतो जयमङ्गलम् लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषाम् इन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयोर्भूयोर्नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः श्री उमामहेश्वराभ्यां नमः श्रीवाणी हिरण्यगर्भाभ्यां नमः श्री सचीपुरन्दराभ्यां नमः श्री अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः श्री सर्वेभ्यो महाजनेभ्यो नमः अयं मुहूर्तः सुमुहूर्तः सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपो ज्योतिरसो अमृतं ब्रह्म महाविष्णोराज्ञयाः प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमे पादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे षष्टिः संवत्सराणां सरस्वती जय मंगलमिदे माता जय जय हे सकल शास्त्रमुलमाई सदलित मंजुळवाणी मंगलमिदे माता आरती कೈ गुरुमा चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजाननं महर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं